पुष्कराक्षो महास्वरः अनादिर्विधाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो वरप्रभुः विश्वकर्मा मनस्पष्टा सर्वेष्टस्तविरोधुमः अग्राह्य शाश्वतः कृष्णो लोहिताक्ष कृतर्दनः प्रभुर्वश्रीकरोद्धामा पवित्रं मङ्गलं परम् ईशानप्राणप्राणो ज्येष्ठश्रेष्ठविनावधिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धर्मी मेधावी विक्रमक्रमः अनुत्तमो दुराधर कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्मा विश्वरहिता प्रजाभवः असंवत्सरो व्याधकर्तयः सर्वदर्शनः अजः सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युतः वृषालविरमेयात्मा सर्वयोगविनिष्ठितः वसुर्वसुमना सत्यः समात्मा संविदः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरावभृर्विश्वयोनिषु विश्रवाः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वनिर्भारो विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्योगः चतुर्दंशश्चतुर्भुजः राजेश्वरभोजनं भोक्ता सहेश्वर जगदादिजः अनभो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांशो नमोघः श्रुतिरोर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः एत्यो वैद्य सदा योगे वीरः बाधवो मधुः अतिन्यो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनिर्देशो श्रीमान् नवेयात्मा महादिव्यः महेश्वासो महेभर्ता श्रीनिवास सदाङ्गतिः अनिरुद्धस्रानन्दो गोविन्दो गोविराम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्तुतः पद्मनाभः प्रजापतिः अमृतः सर्वदक्षिणः सन्दाता सन्धिमास्तिरः अयोधर्मर्षणशास्ता विश्वदात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्यसत्यपराक्रमः निमिषो निमिषश्रग्विवाचस्पतिर्दारधीः अग्रमे श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रवर्धनः असंवर्धको मन्ये गणितो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वगं विश्वभूभ्युः सत्कर्ता सत्कृतः साधुर्जन्मर्नारायणो नरः असङ्ख्येयो गणेयात्मा विशिष्टशिष्टकृत्युचिः सिद्धार्थ सिद्धसङ्कल्प सिद्धिरः सिद्धिसाधनः वृषाहि वृषभो विष्णो वृषपर्वा वृषोधरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपः शिविविष्टप्रकाशनः ओजस्तेजो विजितप्रकाशात्मा प्रधानः रुद्रस्रष्टाक्षरो मन्त्रश्चन्द्रांशो भास्करद्युतिः अमृतांशो भागो शशबिन्दुसुरेश्वरः औषधं जगतस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नरः कामः कामकृतान्तः कामकामप्रदप्रभुः युगादिरज्यमावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रयुनन्दयुतः इष्टो विशिष्टशिष्टे च शिखण्डे नमुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रतिभप्राणः प्राणरो वासवानुजः अपान्विरविशालमप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो धूर्यो वरदो वायुवाहनः वासुदेवो दहद्बालो राजदेवः पुरन्दरः अशोकस्तारणस्तारः शूरशौर्यगणेश्वरः अनुकूलशतावर्तः कर्णीकर्मनिवेक्षणः पद्मनाभो रविन्दाक्षः पद्मगर्भशरीरकृतः महर्धिरुद्धोरुद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयन्तो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् सविदिङ्कयः वीक्षणो रोहितो मार्गो हेतुर्नामोदरः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभरो देव श्रीधरः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानस्थानरो ध्रुवः परर्धि परमस्पष्टः तुष्टपुष्टशुभेक्षणः रामो विरामो विरजो मार्गो ज्ञेयो नयोनयः वीरशक्तिपदांशेषो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवप्रदुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुपदोक्षितः ऋतुः सुदर्शनः कालः परमेश्वरी परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः निस्तारस्तावरस्तानं प्रमाणः प्रीतमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णश्च विश्वो भूर्धर्मयोगो महामखः नक्षत्रमे नक्षत्रे क्षमक्षाम समीरः यज्ञयुज्यो महेजश्च क्रतुसत्रं सदाङ्कतिः सर्वदर्शि भूतात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुहृदः सूक्ष्मः सुघोषः सुपदस्वरः मनोहरो निधक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृतः वत्सरो
वत्सलो वत्सेरत्नगर्भोदरेश्वरः धर्मगुप्तर्मकृत्तरमे सदक्षरमक्षरम् अविज्ञातः सहस्रांशुर्विधाता गुप्तलक्षणः नमस्ते विसत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवगुरुः उत्तरो भगवतिर्भोक्ता ज्ञानगम्यपुरातनः शरीरभूतबुद्भोक्ता कवीन्द्रो भूरिदक्षिणः सोमो तपस्सोमः पुरुषोत्तमः विनयो जय सत्यसन्धो दाशारः सात्वताम्पतिः जीवो विनयिता साक्षी मुकुन्दो विदविक्रमः अम्भो निजर्मन्ता कामहोदनिशयोन्नकः अजो महारः स्वाभाव्यो हितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्माग्रविक्रमः महर्षि कपिलाचार्य कृतज्ञो देहिनीपतिः श्रीपदश्रीधराध्यक्षो महाशङ्करकृतान्तर्गतः महावराहो गोविन्दः सुषेण कनकाङ्गदे गुह्यो कवियोगानो मुक्तशङ्करकलाधरः वेदाशान्तो हितकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महावराः भगवान् भगानन्दी वनमाली हरायः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुरधारुणो द्रविणप्रदः दिवस्पृक्सर्वदव्यासो वाचस्पतिरयोधिकः दिशामासामदस्सामा निर्वाणं भेषजं विषमः सन्न्यासगच्छमः शान्तो निष्ठाशान्तिपरायणः शुभागशान्तिरस्रष्टा कुमुदकुमलेशयः लोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ता जयमगच्छिवः श्रीवत्सवक्षः श्रीवास श्रीपति श्रीपदाम्बरः श्रीरश्रीश श्रीनिवास श्रीनिधि श्रीनिवामनः श्रीधर श्रीधर श्रेय श्रीमान्योक्तत्रयाश्रयः स्वक्षस्सङ्गजतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्यनिर्चिन्न संशयः उदीर्णः सर्वतश्चक्षुरणीकः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मादर्शकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रत्युम्नो विदविक्रमः कालनेमिहावीरः शौरेशूदजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेव कामपाल कामीकान्तकृतागमः अनिर्देशः पूर्वेश्वर वीरोऽनन्तो धनञ्जयः ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महागमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः शौर्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूर्णयः पुण्य पुण्यकीर्तिगणामयः मनोजवस्य ददरो वसुरैका वसुप्रदः वसुप्रदो वासुदेवो वसुरवसुमनाहविः सद्गते सत्कृते सत्ता सद्भूति सत्परायणः शूरसेनो यजश्रेष्ठः सन्निवासस्यामनः भूतावासो वासुदेवः सर्वासुजयोधनः दर्पः दर्पणो दुःखो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्नित्यमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एकोनैकसमत्कं यत्तत्पदनमुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गजे वीरः विषमशून्यो धृताशीलचलश्चलः अमामी मानरो मान्यो लोकस्वामी त्रिलोकद्वयः